अपराधक्षमापनस्तुतिस्तोत्र। रसज्ञावशातारकं स्वादुलभ्यं गृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। वियोन्यन्नन्तरे दैवदाढ्यात् विभो प्रागृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। मया मातृगर्भस्थितिप्राप्तकष्टात् गृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। मया जातमात्रेण सम्मोहितेन गृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। मया क्रीडनासक्तचित्तेन बाल्ये गृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। मया यौवने ज्ञानतो भोगतोषात् गृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। मया स्थाविरे निघ्न सर्वेन्द्रियेण गृहीतं कदाचिन्न ते नाम दत्त। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। ऋषिकेश मे वाङ्मनः कायजातं हरे ज्ञानतो ज्ञानतो विश्वसाक्षिन्। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। स्मृतो ध्याता वाहितोऽस्य चिरतो वा न गीतस्तुतो वन्दितो वा न जप्तः। क्षमस्वापराधं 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 प्रभो क्लिन्नचित्त। दयाब्धिर्भवादृढन्न सागाश्च मादृक् भवत्याप्तमन्तोर्भवान् मे शरण्यः। यथालम्बनं भूर्हि भो निस्तृताग्रे इति प्रार्थितं दत्तशिष्येण सारम्। इति श्री परमपूज्य परिव्राजक श्री वासुदेवानंद सरस्वती विरचितम् अपराध क्षमापन स्तुति स्तोत्रं सम्पूर्णम्।